कुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेदे वरदेति दयापरेदे भक्तप्रियेदे बवलुण्डनकोविधेदे नादेदि नाकशयनेदि जगन्निवासे ज्वालापिनं प्रतिपदं गुरु मे मुकुन्द। जय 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 देवो देवकी नन्दनोऽयं जय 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 कृष्णो विष्णुवंशप्रदेवः जय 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 मेघश्यामलकोमलाङ्गो जय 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 प्रतिपालनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्ययासे भवन्तमेकान्तमियन्तमर्थम् अभिस्मृतित्वच्चरणारविन्दे भवे भवे भवत्प्रसादा नाकं वन्दे तव चरणयोद्वन्तमद्वन्तकेतोः कुम्भे भाकं कुरुमविहरे नारकं नावनेतुं रम्या रामा व्रजतनलता नन्दने नाविरन्तुं भावे भावे हृदयपमने भावयेयं भवन्तं नास्ताद्धर्मे न वचनचिये नैव कामो बभोगे यत् भव्यं भवद् भगवन् पूर्वकर्मानुरूपम् एतत् प्राप्तं मम भगवतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोजकयुतकथा निश्चला भक्तिरस्तु देवि वा भुवि वा ममासु वासो नरके वा नरकान्तकप्रकामम् अवधिविरचारदारबिन्दौ चरणं ते मरणे विचिन्तयामि। कृष्ण त्वदीयपदपङ्कजपञ्चनान्दम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये तव पादपितैः कण्ठापरोदनविधौ स्मरणं कुदस्ये चिन्तयामि हरिणेम सन्ततं मन्दमन्दहसिताननाम्बुधं नन्दगोपतनयं परात्परं नारदादिमुनिग्रन्थवञ्चितं हरच्छरणा सरोजे कान्तिमन् नेत्रमीने श्रममिषिभुजवेषु व्याकुले पादमार्ते हरिसरसेविकाचाप्यधेजो जलकौ पवमरपरकिन्न तेजमध्यजामि सहस्रनयने ससङ्कटघ्रे मुरक्षितिमाभिरमस्य चित्तरन्तुं सुखतरमवरं न जाने हरिच्छरणा स्मरणामृतेन तुल्यं मापे मन्दमनो विचिन्त्य बहुधा यामेचरं यातना नामेन प्रभवन्ते पापरिभव स्वामी ननु शीतरक आलस्यं व्यपनीय भक्तिसुलभं त्याज्य नारायणं लोकस्य वसनापनोदनकरो दासस्य किं न क्षमः भवजलजे कथानां कदानां सुखदुःखितृकलत्रघ्राणपादातिदानां विषमविषयतो ये भज्यतमप्लवानां भवज शरणमेकोऽभीष्टबोधो नराणां भवजलजे महादं दुस्तरं निस्तरेयं पदमकमिति छेदो मास्मक पादबद्धम् सरसिज श्रुते देवे पावके भक्तिरेका नरकभेदिनिषन्नाथारयस्य तृष्णा तोयमचनपवनो दूरमोहो विमाने तारावत्ययतनय सकजा रागसङ्काकुले। संसाराय मखदि जलधौ मज्जता नस्तिकामम् पादाम्भोजे भरत भवतु भक्तिनामं प्रयच्छ मोक्षं क्षीणपुण्या सनमनिपवधु भक्तिहेदापदाब्धे मोक्षासन्धाव्यकण्ठं तव सवितमपाख्याख्यताख्यानजातम् मोस्मोचं माधवधामभि भुवनपदे शेततापन्नुमानो महापूर्वं वत्सभर्या व्यजितबलगितो जन्म जन्मान्तरेऽपि जिह्वे समं मुरलिभो क्षेतोद्भजशीतरम् पाणिध्वं समक्षयोच्युतपद श्रोद्वयं शृणोतु कृष्णं लोकयलोचनद्वयाकरे कच्छाङ्गरे युग्मालयम् यत्र प्राणमुखन्दपादतुलसीं नमादोषसं लोके लोकासुन्दप्रचोदमन्नव्यां चिकित्सामि मां यो समुदाहरन्ति मुनयो यों व्याख्या मल्क्यादयः अन्तर्ज्योतिरमेयमेकम् अमदं कृष्णाख्यमापि यथां तद्भेदं परमौषधं वितनुते निर्वाणमात्यन्तिकम् ते मह्या परमं हितं शृणुदवो वक्ष्यामि संक्षेपतः संसारानवममापदूरे बहुलं सम्यक् परिस्थिता नानाज्ञानमपाचेतसि नमो नारायणयेत्यमम् मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयत्वं मुहुः वृद्धेर्नरोपयासिकनिका पल्कुस्फुलिङ्गो नलः वेदो निःस्वसनं मरुद्धनतरं तन्त्रं सूक्ष्मं नमः सुत्रारुद्रपितामकप्रभुजय यदा समस्तासुराः सृष्टे यत्र धावको विजयते भूमावसुतावतीं भक्तेनाञ्जलिमानतेन शिरसा पात्रे स्वरूपोत्तमैः कण्ठेन स्वरकत्करेदनने मोक्षेण पाष्पाम्बुना नित्यं वत्सरणारविन्दयुगल ध्यानामृतात्वादीनाम् अस्माकं सरसीरकाक्ष सततं सम्पद्यतां जीवितम् हे गोपालक हे वभाजनजे हे सिन्धुकन्यापधे हे हंसाजक हे गजेन्द्र करुणापारिण हे माधव हे रामाज हे जयत्रय गुरु हे पुण्डरीकाक्षमां हे गोपी जगन्नाथ पालय परं जानामि नत्माभिः भक्ता आय भुजङ्गकारुडमणि त्रैलोक्यरक्षामणिः गोपेलोचनचातकापुरमणि सौन्दर्यमुद्रामणिः यत्कान्तामणि रुक्मणि कणकुचद्वन्द्वैकभोजामणिः श्रेयो देवशिखातिशतुरो गोपालचूडामणिः छत्रच्छेदैकमन्त्रं सकलमुपदिशल्वाक्यसम्भूज्यमन्त्रं संसारोद्धारमन्त्रं समुपचिततमसङ्कनिर्याणमन्त्रं सर्वैश्रियमन्त्रं व्यसनभुजगसङ्कष्टसङ्क्राणमन्त्रं यद्वेषकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रं व्यामोह प्रसमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्येराते करौषधं जगता सञ्जीवनैकौषधं भक्त्याद्यन्तकितौषधं पवपयतत्त्वं सिनैकौषधं श्रेयत्रातिकरौषधं पिबमनसि कृष्ण दिव्यौषधम्। आम्नां याव्यसनो यरन् यरदिदं देवभृतं यद्वहं मेधचेतफलानि पूर्तविजय सर्वे कुतं पस्वनीं एता नाम महागणानि सकटस्नानं विना यत्पदद्वन्द्वं पूरक संसृते विचरिते देवच नारायणः श्रीमन्नाम भोज नारायणाख्यं तेन प्राप्तुवांसितं भाविमोभि पूर्वं वाक्यवृत्तानसरस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् मज्जन्मन फलमिदं मदकैलपारे मत्प्रार्थनीयमदनुप्रकयेष एव भक्त्य प्रत्य पैसारकभृत्य प्रेत्य प्रत्यच प्रत्यगिरिमा स्मरलोकनाथ किं नादेन पुरुषोत्तमे त्रिजगतामेकातिरे चेदसा चेयस्वस्य पदशतातरिशिरे नारायणे तिष्ठति यं कच्च पुरुषोत्तमं कलिभयग्रामे चमल्पातधम् सेवायमृगयामगे नरमगो मूकावराकावयं मदनपरिहरण स्थितं मदिये मनसि मुकुन्दपदारविन्दतां हरणयण कृशानुना कृशोषि स्मरशिरचक्रपराक्रमं मुरारेः तत्त्वं कृपाणानि परं परस्मो मदक्षरन्तीव तथा फलानि प्रावत्य प्राञ्जलिरस्वे जिह्वे नामानि नारायणकोशदानि इदं शरीरं परिणामपेचलं पदत्यवश्यं स्वदसन्ने किमौषधे गच्छति मूलभृतिपते निरोमयं कृष्णरसायनं पिब ताराभारा परवर परवरसुता ते तनुजो विरिञ्चिः तोता देवस्तव सुरपदा प्रत्यभक्तप्रसादः मुक्ते माया जगदविकलं तावकि देवकीर्ते माता मित्रं वदरभुसुतत्वय्यतो यन्न जाने कृष्णो रक्षगुरो जयत्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरचक्रवो विनिकता कृष्णाय गुह्यं नमः। कृष्णादेव समर्पितं जगदिदं कृष्णस्य दासोऽहं कृष्णे धिष्ठय सर्वमेतत् हे कृष्ण रक्षस्व मां। तत्त्वं प्रसीद भगवन् कुरुमय्यनाथे विष्णो प्रभा परमकारुणिक किल त्वं संसारसागरनिमग्नमनन्ददीनम् उत्तत्त्वमखसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपद्मं पादपङ्कजं करोमि नानाभोजनं सदा वदामि नानानाम निर्मलं वदामि नारायण तत्त्वम् अव्ययम्। श्रीनाथनारायण वासुदेव श्रीकृष्ण भक्तप्रियचक्रपाणि श्रीपद्मनाभासितकैरपारे श्रीरामभद्राच हरे मुरारे अनन्त वैकुण्ठ मुकुन्द कृष्ण गोविन्द दामोदर माधवेति भक्तं समर्थोऽपि न भक्ति कचे अहो जनानां व्यसनाविमुख्यं ध्यायन्ति ये विष्णुमनन्तमव्यं सिद्धत्वमध्ये सततं व्यवस्थितं समाधिधानां सततभयप्रदं ते यान्ति परमाय वैष्णवीं क्षीरसागरतरङ्गशेखराचारतारहितचारुमूर्तिये भोगे भोगशयनसागिनी माधवाय मदिविद्विषे नमः। ಶ್ರೀರತ್ನಾಕರ ತರಂಗ ಶೇಖರಾಚಾರ ಕಾಗಯುಗ ಚಾರುಮೂರ್ತಿಗೆ ಭೋಗೆ ಭೋಗ ಸೈನೇಯ ಸಾಯಿನಿ ಮಾಧವಾಯ ಮಧುರಿತ್ ವಿಷೇ ನಮಃ. यस्य प्रियौ त्रिजितरो कपिलो कबीरो मित्रौ जन्मवरभद्रसर्वावबोधा तेनाभुजा च चरणाभुजसत्पथेन वाचा कृता कृतिर्यौ कुलशेखरेण। यस्य प्रियौ त्रिजितरो कपिलो कबीरो मित्रौ जन्मवरभद्रसर्वावबोधा तेनाभुजा च चरणाभुजसत्पथेन वाचा कृता कृतिर्यौ कुलशेखरेण. முகுந்தமால சம்பூர்ணம். குலசேகர ஆழ்வார் திருவடிகளே சரணம்.